निमित्तभूतमेतत्तु श्रोतुमस्यामहत्प्रियं दृश्यते च स्फुरच्चक्षुः पद्मपत्रमिवायतं ईषद्धि हृषितो वास्य दक्षिणाया यदक्षिणः अकस्मादेव वैदेह्याः बाहुरेखप्रकम्पते करेणुहस्तप्रतिमः सव्यश्चोरुरणुत्तमः वेपन् कथयति वास्य राघवं पुरतस्थितम् पक्षी च शाकानिलयं प्रविष्टः पुनः पुनश्चोत्तमसान्त्ववादी सुरवागतं वाचमुदीरयानः पुनः पुनश्चोदयतीव हृष्टः ततः सा श्रीमती बाला भर्तुर्विजयहर्षिता अवोचद् यदि तत्तत्यं भवेयं शरणं हि वः इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये सुन्दरकाण्डे सप्तविंशः सर्गः अष्टाविंशः सर्गः सा राक्षसेन्द्रस्य वचो निशम्य तद्रावणस्य प्रियमप्रियार्ता सीता वितत्रासयता वनान्ते सिंहाभिपन्ना गजराजकन्या सा राक्षसीमद्यगता च भीरो वाग्भिर्भृशं रावणतर्जिता च कान्तारमध्ये विजने विसृष्टा बालेव कन्या विललापसीता सत्यं बतेदं प्रवदन्ति लोके नाकालमृत्योर्भवतीति सन्तः यत्राहमेवं परिबत्स्यमाना जीवामि यस्माक्षणमज्ञपुण्या सुखाद्विहीनं बहुदुःखपूर्णम् इदं तु नूनं हृदयं स्थिरं मे विधीर्यते यन्न सहस्रदाद्य वज्राहतं शृङ्गमिवाचलस्य नैवास्ति नूनं मम दोषमत्र वद्याहमस्या प्रियदर्शनस्य भावं न चास्याहमनुप्रदातुम् अलं द्विजामन्त्रमिवाद्विजाय तस्मिन्ननागच्छति लोकनाथे गर्भस्थजन्तोरिव शल्यकुन्तः नूनं ममाङ्गाण्यचिरादनार्यः शस्त्रैर्षितैश्चेत्स्यति राक्षसेन्द्रः